श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां हृदये सर्वविद्यानां दक्षिणामूर्तये नमः। ओम गंधनानां भागवतं वरामहे वरिंगवीनां भुवस्तवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रुतवन्नो दिविश्रीदसादनम् श्रीमन्महागणाधिपतये नमो नमः। ओम शुभाभ्यागुरुमणि महोदये श्रीमहाविष्णुराज्ञवन्तास्य अद्यकर्मणः दीयप्रदारे श्रीवराहदेवस्तनं वन्दने गुरुदेवमागे जम्बोर्धेवे भरतवर्षे भरतखण्डे रोहदक्षिणदिग्भागे श्रीशैलस्यवानिन्यप्रदेवे कृष्णागोधावर्योः मध्यप्रदेशे यजमानस्याः श्रीनारश्चारादेवतापीठमध्ये श्री वाराहीदेवताजनारविन्दसन्निधौ स्मरवर्तमानं व्यवहारिका चान्द्रमानेनमस्ति श्री प्रभादीचक्रसंवत्सराणामध्ये श्री विश्वावसनामसंवत्सरे अतः उत्तरायणकाले ईश्वरतो आषाढमासे शुक्लपक्षे पञ्चमी ऋतुभ्यां मासभावासरस्तु शुभमासे शमनक्षत्रे शुभयोगेश्वरकरण एवं वनविशेषविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य गोत्रोद्भवायाम् यमानस्याः श्रीमान् श्रीमतः गोत्रोद्भवस्य गार्गे गोत्रोद्भवस्य शक्तनामनामधेयस्य शक्तनामधेयस्य ॐ सहस्रचन्द्रगोत्रोद्भवस्य सुराधानामधेयस्य साहित्यनामधेयस्य यजमानस्याः भरद्वाजगोत्रोद्भवस्य वनजानामधेयस्य दामोदरनामधेयस्य शिवगोत्रोद्भवस्य कनिष्कानामधेयस्य हरिजानामधेयस्य भरद्वाजगोत्रोद्भवस्य श्रीरामशरणनामधेयस्य तस्य गार्गे गोत्रोद्भवस्य शेषकरनामधेयस्य ऋषिकल्पगोत्रोद्भवस्य ओमप्रकाशनामधेयस्य कवितानामधेयस्य हेमालगोत्रोद्भवस्य शिवनागेश्वररावनामधेयस्य शिवकुमारीनामधेयस्य वल्लभगोत्रोद्भवस्य श्रीनिवासनामधेयस्य कृपणानामधेयस्य रसवर्मानामधेयस्य यजमानस्य भरद्वाजगोत्रोद्भवस्य शिवसुब्रह्मण्यनामधेयस्य रामलक्ष्मीनामधेयस्य मृगालगोत्रोद्भवस्य ब्रह्मनामधेयस्य नागवल्लीगोत्रोद्भवस्य गोविन्दराजनामधेयस्य यजमानस्य कौशिकगोत्रोद्भवस्य विजयकृष्णनामधेयस्य सहवृन्दानाश्रीवत्सगोत्रोद्भवस्य कृष्णानामधेयस्य मधुगोपालनामधेयस्य मध्यनवरगोत्रोद्भवस्य रविवर्यनामधेयस्य चैतन्यनामधेयस्य श्रेयानामधेयस्य ललितनामधेयस्य रुद्रादेवीनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य आदित्यनामधेयस्य स्वातीनामधेयस्य वसुरेड्डिगोत्रोद्भवस्य विजयदुर्गारामनामधेयस्य वीरमाधवनामधेयस्य नन्दश्रीनामधेयस्य उर्विश्रीनामधेयस्य पूर्णगोत्रोद्भवस्य गोपालनामधेयस्य सुभद्रानामधेयस्य सुभद्रनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य नागेन्द्रनामधेयस्य चित्रानामधेयस्य अम्बोलिगोत्रोद्भवस्य मोहननामधेयस्य नाडिदसगोत्रोद्भवस्य श्रीनिवासशिरोमणनामधेयस्य मधुरवाणीनामधेयस्य हरिदसगोत्रोद्भवस्य हरिशङ्करप्रसादनामधेयस्य गार्गीनामधेयस्य तोरागोत्रोद्भवस्य मल्लयानामधेयस्य भरद्वाजगोत्रोद्भवस्य राममूर्तनामधेयस्य धन्याकुलगोत्रोद्भवस्य वेङ्कटवरावनामधेयस्य राज्यलक्ष्मीनामधेयस्य शिवगोत्रोद्भवस्य सङ्गम्मानामधेयस्य आर्यानामधेयस्य सुभम्मानामधेयस्य महितानामधेयस्य सुकन्यानामधेयस्य सावित्रनामधेयस्य गिरिशङ्करगोत्रोद्भवस्य मातनामधेयस्य शङ्करनामधेयस्य शङ्करगोत्रोद्भवस्य वेङ्कटनामधेयस्य गोविन्दनामधेयस्य हरिवर्धनगोत्रोद्भवस्य गोपीनामधेयस्य कृष्णानामधेयस्य वारणायगोत्रोद्भवस्य श्रीनिवासनामधेयस्य उमामहेश्वरनामधेयस्य वामनपादगोत्रोद्भवस्य श्रीनिवासायननामधेयस्य प्रशान्तीनामधेयस्य चक्रगोत्रोद्भवस्य साम्बशकरामनामधेयस्य वर्धस्त्रीनामधेयस्य वैडमालगोत्रोद्भवस्य शिरीशानामधेयस्य गोत्रोद्भवस्य प्रभाकरनामधेयस्य वेङ्कटलक्ष्मीनामधेयस्य वैडमालगोत्रोद्भवस्य प्रागवनामधेयस्य वैट्रेयगोत्रोद्भवस्य वेङ्कटेश्वररामनामधेयस्य नलिनीनामधेयस्य वैडिशलगोत्रोद्भवस्य ब्रह्मानन्दनामधेयस्य नागेश्वरनामधेयस्य नरोलगोत्रोद्भवस्य राजेन्द्रनामधेयस्य
श्रीशुक्लगोत्रोद्भवस्य सन्तोषनामधेयस्य सुषमादेवीनामधेयस्य उल्लग्लगोत्रोद्भवस्य रघुकुमारनामधेयस्य चन्द्रगणनामधेयस्य जनीलगोत्रोद्भवस्य विजयकुमारनामधेयस्य लक्ष्मीकान्तनामधेयस्य सुवर्णसगोत्रोद्भवस्य वीरभद्राचार्यनामधेयस्य नागमेयं चन्द्रमौळिनामधेयस्य कञ्चर्लगोत्रोद्भवस्य लक्ष्मीनामधेयस्य काश्यपसगोत्रोद्भवस्य श्रीनिवासनामधेयस्य वेङ्कटनागपतवल्लीनामधेयस्य शिवगोत्रोद्भवस्य आशन्नामधेयस्य ऐरम्मानामधेयस्य चन्द्रावलिगोत्रोद्भवस्य वेङ्कटनामधेयस्य मल्लिकानामधेयस्य गङ्गापुत्रगोत्रोद्भवस्य सत्यराजकुमारनामधेयस्य कश्यपगोत्रोद्भवस्य गोपालनामधेयस्य मूर्खगोत्रोद्भवस्य नागवेङ्कटरामकृष्णनामधेयस्य शिवचन्द्रगुप्तनामधेयस्य भरद्वाजगोत्रोद्भवस्य शेषकुमारनामधेयस्य नागश्रीमाधवनामधेयस्य हरिनामलगोत्रोद्भवस्य शेषरत्ननामधेयस्य श्रीमन्तीनामगोत्रोद्भवस्य वेङ्कटनागरीनामधेयस्य लक्ष्मीनामधेयस्य भरद्वाजगोत्रोद्भवस्य कृष्णारामनामधेयस्य शशिकलानामधेयस्य भरद्वाजगोत्रोद्भवस्य श्रीनिवासनामधेयस्य यशानामधेयस्य हरदसगोत्रोद्भवस्य गोपालकृष्णमूर्तिनामधेयस्य परिवारगोत्रोद्भवस्य किरण्नामधेयस्य कोटीश्वरनामधेयस्य नगरगोत्रोद्भवस्य मल्लेश यादवनामधेयस्य राधानामधेयस्य ईश्वरगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य सत्यवदनामधेयस्य हरदसगोत्रोद्भवस्य रघुरामशर्मनामधेयस्य श्रीहरिशरनामधेयस्य रेचल्लगोत्रोद्भवस्य नगरनामधेयस्य श्रीनिवासनामधेयस्य रेचल्लगोत्रोद्भवस्य वेङ्कटरघुरामनामधेयस्य पामरनामधेयस्य शङ्कुगोत्रोद्भवस्य श्रीनिवासरामनामधेयस्य सत्यरामनामधेयस्य हिमजानामधेयस्य वण्डोदगोत्रोद्भवस्य रमेशनामधेयस्य अनुषानामधेयस्य राविगोत्रोद्भवस्य श्रीरामनामधेयस्य पालकायगोत्रोद्भवस्य राजेन्द्रदेवास्य राजेन्द्ररामस्य लक्ष्मीनामधेयस्य मार्कण्डेयगोत्रोद्भवस्य मधुसूदनरामनामधेयस्य नक्षत्रनामधेयस्य रसागरगोत्रोद्भवस्य सुधाकरनामधेयस्य राधानामधेयस्य श्रीवत्सगोत्रोद्भवस्य मुरलीकृष्णनामधेयस्य श्रीलक्ष्मीनामधेयस्य वत्सगोत्रोद्भवस्य वेङ्कटनागकृष्णनामधेयस्य ज्योतिनामधेयस्य शरद्गरसायशरत्नामधेयस्य शरण्यनामधेयस्य वैवालगोत्रमानस्य सुभद्रसगोत्रोद्भवस्य नरसिंहाचार्यनामधेयस्य विष्णुवेणीनामधेयस्य दत्तसगोत्रोद्भवस्य जयप्रसादरामनामधेयस्य मञ्जुलानामधेयस्य गुरुगोत्रोद्भवस्य रघुबाबनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य माधवकुमारगौडनामधेयस्य कवितानामधेयस्य गुरुगोत्रोद्भवस्य रघुबाबनामधेयस्य पद्मावतनामधेयस्य सहकुटुम्बानां देशगोत्रोद्भवस्य सम्पदरामनामधेयस्य सत्यानामधेयस्य महामन्देवूरनामधेयस्य महन्नब्दुलनामधेयस्य ऐवालगोत्रोद्भवस्य रघुपतिराजनामधेयस्य सहकुटुम्बानां देशगोत्रोद्भवस्य भारतप्रसादनामधेयस्य ज्योतिनामधेयस्य वैष्णवनामधेयस्य भार्गवसगोत्रोद्भवस्य नवीनभार्गवनामधेयस्य नीलगोत्रोद्भवस्य श्रीष्कनाथनामधेयस्य भक्तसाधनामधेयस्य विष्णुनामधेयस्य ट्रान्स्फरोद्भवस्य वेङ्कटेश्वरघाटसाधनामधेयस्य सत्यनामलक्ष्मीनामधेयस्य आकसेनगोत्रोद्भवस्य सत्यनारायणनामधेयस्य गोविन्दम्मानामधेयस्य कौण्डिन्यगोत्रोद्भवस्य अय्यगारि श्रीहरिदत्तामधेयस्य चन्द्रकान्तं नामधेयस्य ब्रह्मणाम् ऐडियालगोत्रोद्भवस्य चाणक्यरामनामधेयस्य लावण्यानामधेयस्य कौण्डिन्यगोत्रोद्भवस्य श्रीहरिनामधेयस्य चन्द्रकान्तं नामधेयस्य श्रीवत्सगोत्रोद्भवस्य भजमाशकरनामधेयस्य रविकुमारशर्मनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य मोहनश्रीकृष्णशर्मनामधेयस्य नागशातुर्यानामधेयस्य ग्रन्थशलगोत्रोद्भवस्य हेमन्तकृष्णकुमारनामधेयस्य मानसानामधेयस्य बलिहरिगोत्रोद्भवस्य नागवेङ्कटरामनामधेयस्य सुभाकृष्णनामधेयस्य उत्सवगोत्रोद्भवस्य वेङ्कटनामधेयस्य हरिग्रहनामधेयस्य रेचन्द्रगोत्रोद्भवस्य भानुप्रमोदनामधेयस्य ज्योतिनामधेयस्य वैष्णवनामधेयस्य अक्षरगोत्रोद्भवस्य मुरलीकृष्णनामधेयस्य आदर्शनामधेयस्य ऐवालगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य कौशिकगोत्रोद्भवस्य रविशङ्करनामधेयस्य सुवर्णगोत्रोद्भवस्य शङ्कराभद्रनामधेयस्य शिवप्रसादनामधेयस्य धीरसगोत्रोद्भवस्य गणेशनामधेयस्य अञ्जनेयनामधेयस्य अङ्गीरगोत्रोद्भवस्य हरिकुमारनामधेयस्य भरद्वाजगोत्रोद्भवस्य विद्यानामधेयस्य श्रीरामनामधेयस्य
इलगोत्रोद्भवस्य वैकुण्ठप्रसादनामधेयस्य इन्दिरानामधेयस्य वैवालगोत्रोद्भवस्य गोविन्दनामधेयस्य लिङ्गवत्तानामधेयस्य श्रीगलगोत्रोद्भवस्य लिङ्गप्रसादनामधेयस्य इन्दिरानामधेयस्य धमालगोत्रोद्भवस्य वेणुगोपालनामधेयस्य वीणानामधेयस्य मौद्गल्यगोत्रोद्भवस्य अर्कोटिकुमारप्रसादनामधेयस्य कनशकुमारनामधेयस्य सहब्रह्मणाम् रामगोत्रोद्भवस्य उत्तमनामधेयस्य भूमकानामधेयस्य आनन्दगोत्रोद्भवस्य लक्ष्मीनेन श्रीष्मानामधेयस्य लक्ष्मीनामधेयस्य सहब्रह्मणाम् सर्वानस्याः मनोगोत्रोद्भवस्य रत्नावलीप्रसादनामधेयस्य मल्लिकानामधेयस्य गिरीशनामधेयस्य नावलीश्वररावनामधेयस्य कमण्डलमहार्षगोत्रोद्भवस्य श्रीकान्तनामधेयस्य मीरानामधेयस्य नवलगोत्रोद्भवस्य वीरान्यनामधेयस्य गौरीनामधेयस्य भरतकालगोत्रोद्भवस्य अक्कालनामधेयस्य श्रीकन्यानामधेयस्य सर्वानस्याः गोत्रोद्भवस्य गिरिभद्रगोत्रोद्भवस्य मौनस्थायीश्वरनामधेयस्य वृत्तकुलगोत्रोद्भवस्य सत्यनामधेयस्य स्मृतिनामधेयस्य हिन्दुकुलगोत्रोद्भवस्य चन्द्रयानामधेयस्य त्रिकम्मानामधेयस्य कृष्णगोत्रोद्भवस्य भगवान्नामधेयस्य राजलक्ष्मीनामधेयस्य शतशालगोत्रोद्भवस्य प्रभाकरनामधेयस्य शोभानामधेयस्य रक्तगोत्रोद्भवस्य नागार्जुननामधेयस्य कन्नानामधेयस्य रामभागोत्रोद्भवस्य वीरवेङ्कटनामधेयस्य लक्ष्मीनामधेयस्य नृसादापुत्रनामधेयस्य आनगोत्रोद्भवस्य वेङ्कटनामधेयस्य वीयानामधेयस्य वनगोत्रोद्भवस्य तिरुनामधेयस्य वीरानामधेयस्य रत्नाभिषगोत्रोद्भवस्य रामचन्द्रनामधेयस्य जयमानामधेयस्य गन्धर्वगोत्रोद्भवस्य नरसिंहानामधेयस्य चन्द्रगणामधेयस्य रामचन्द्रगोत्रोद्भवस्य शिवसारज्ञानामधेयस्य सुब्रह्मण्येश्वरनामधेयस्य वीरानामधेयस्य हरिसगोत्रोद्भवस्य सायवनीरनामधेयस्य वैष्णवनामधेयस्य औनन्दगोत्रोद्भवस्य राजमल्लिनामधेयश्वरनामधेयस्य शिवगोत्रोद्भवस्य कामेश्वरजननामधेयस्य सह ब्रह्माणां सह बान्धवानां सह भक्तकोटिजनानाम् अस्य यजमानस्याः क्षेमस्थैर्यधैर्यविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धनमानधीश्वर्यकाम्यमोक्षदिगर्भिः फलपुरुषाभिवृद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मनोरथमनोवाञ्छाफलसिद्ध्यर्थं यजमानस्य उन्नतायारोग्यताफलसिद्ध्यर्थं सकलशत्रुबाधानिवारणार्थं सकलदृष्टिदोषपीठपरिहारसिद्धिद्वारा उन्नता मनःशान्तियोगिनावसिद्ध्यर्थं धनकनकवस्तुवाहनश्चैश्वर्याभिवृद्ध्यर्थं यजमानस्य व्यापारणङ्गेन अभिवृद्धियोगिनावसिद्ध्यर्थं उत्तमस्थानलभ्यावसिद्ध्यर्थं श्रीवश्यवाराहीदेवतायै नमो नमः प्रातःकाले शक्तिः अर्चनपूजां च करिष्ये